चतुर्नवतितमं दशकं 94 तत्त्वज्ञान उत्पत्तिः। शुद्धा निष्कामधर्मैः प्रवरगुरुगिरा त्वत्स्वरूपं परं ते शुद्धं देहेन्द्रियादिव्यपगतम् अखिलव्याप्तमावेदयन्ते नानात्वस्थौल्यकार्ष्यादितु गुणजवपुः सङ्गतोऽध्यासितं ते वह्नेर्दारुप्रभेदेष्विव महदनुता दीप्तता शान्ततादी आचार्याख्याधरस्तारणी समनुमिलच्छिष्यरूपोत्तरारणी आवेदोद्भासितेन स्फुटतरपरिबोधाग्निना दह्यमाने कर्मालीवासना तत्कृत तनुभुवन भ्रान्तिकान्तारपूरे दाह्याभावेन विद्याशिखिनि च विरते त्वन्मयी खल्ववस्था एवं त्वत्प्राप्तितोऽन्यो न हि खलु निखिल क्लेशहानेरुपायः नैकान्तात्यन्तिकास्ते कृशवत् अगदषड्गुण्यषट्कर्मयोगाः दुर्वैकल्यैरकल्या अपि निगमपथाः तत्फलान्यप्यवाप्ताः मत्तास्त्वां विस्मरन्तः प्रसजति पतने यान्त्यनन्तान् विषादान् त्वल्लोकादन्यलोकः क्वनुभयरहितो यत्परार्धद्वयान्ते त्वद्भीतः सत्यलोकेऽपि न सुखवसतिः पद्मभूः पद्मनाभ एवं भावे त्वधर्मार्जितबहुतमसां का कथा नारकाणां तन्मे त्वं चिन्धिबन्धं वरद कृपणबन्धो कृपापूरसिन्धो याताथ्या त्वन्मयस्यैव हिममन विभो वस्तुतो बन्धमोक्षौ मायाविद्यातनुभ्यां तव तु विरचितौ स्वप्नबोधोपमौ तौ बद्धे जीवद्विमुक्तिं गतवति च विधातावती तावदेको भुङ्क्ते देहद्रुमस्थो विषयफलरसान् नापरो निर्व्यतात्मा जीवन्मुक्तत्वमेवं विधमिति वचसा किं फलं दूरदूरे तन्नामाशुद्धबुद्धेः न च लघुमनसश्चोदनं भक्तितोऽन्यत् तन्मे विष्णो कृषिष्ठाः त्वयि कृतसकलप्रार्पणं भक्तिभारं येन स्यां मंक्षु किञ्चित् गुरुवचनमिलत् त्वत्प्रबोधस्त्वदात्मा शब्दब्रह्मण्यपीह प्रयथितमनसः त्वां न जानन्ति केचित् कष्टं वन्ध्यश्रमास्ते चिरतरमिह गां बिभ्रते निष्प्रसूतिं यस्यां विश्वाभिरामाः सकलमलहरा दिव्यलीलावताराः सच्चित्सान्द्रं च रूपं तव न निगदितं तां न वाचं भ्रियासं यो यावान् यादृशो वा त्वमिति किमपि नैवावगच्छामि भूमन् एवं चानन्यभावः त्वदनुभजनमेव आद्रिये चैद्यवैरिन् त्वल्लिङ्गानां त्वदङ्घ्रिप्रियजनसदसां दर्शनस्पर्शनादिः भूयान्मे त्वत्प्रपूजा नतिनुति गुणकर्माणुकीर्त्यादरोऽपि
यद्यल्लभ्येत तत्तत् तव समुपहृतं देवदासोऽस्मि देहं त्वद्गेहोन्मार्जनाद्यं भवतु मममुहुः कर्मनिर्मायमेव सूर्याग्निब्राह्मणात्मादिषु लसितचतुर्बाहुमाराधये त्वां त्वत्प्रेमार्धत्वरूपो मम सततमभिष्यन्दतां भक्तियोगः ऐक्यं ते दानहोमव्रतनियम तपः साङ्ख्ययोगैर्दुरापं त्वत्सङ्गेनैव गोप्यः किल सुकृतितमा प्रापुरानन्दसान्द्रम् भक्तेष्वन्येषु भूयस्वपि बहुमनुषे भक्तिमेव त्वमासां तन्मे त्वद्भक्तिमेव दृढय हर गदान् कृष्णवातालयेश सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द श्री गुरुवायूरप्पा शरणं श्री हरये नमः।